उद्रासोज्रवितरो भवन्ति मानो मर्यारीरिगरायुगन्योः अदितिजोरदितिरन्तरिक्षमदितिर्माता सविता सवितः देवादिति पञ्चजनादितिजातमदितिजन्ममाद्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगरयः शान्तिः मर्मदया देवाः शान्तिरेव शान्तिः सामा शान्तिरेवी यतो यथा समीहसे ततो नो अभयं पुरुषन्नः गुरुप्रजाभ्यो भयं न शान्तिर्भवतु वामास्तेन जातवेत्वा नवदितस्मरेत ॐ श्री महागणाधिपतये नमः ॐ लक्ष्मीनारायणाभ्यां नमः ॐ उमामहेश्वराभ्यां नमः ॐ वाणीर्निगुणाभ्यां नमः ॐ सजीवरुद्राभ्यां नमः ॐ मातापितृदेवतेभ्यो नमः ॐ इष्टदेवताभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ वासुदेवताभ्यो नमः ॐ सर्वभूतेभ्यो नमः ॐ सर्वभूतेभ्यो नमः ॐ वेददेवताभ्यो नमः ॐ श्रीगुरुदेवतेभ्यो नमः ॐ सत्यव्यो ब्राह्मणेभ्यो